नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लव युगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्वलां भगवती वंदे जगन्मातरं ॐ शांति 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 सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शांति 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 नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदिभ्यो मामृषय मन्त्रकृत मन्त्रपतय परादुर्माहमृषि मन्त्रकृत मन्त्रपते परादा वैश्वदेवी वाचमुद्यासकं शिवामदस्ता जुष्टा देवेभ्य शर्म मे शर्म पृथिवी शर्म विश्वमिदं जगते शर्म चंद्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूया सम्प्राणापानौ मृत्योर्मापातं प्राणापानौ माम हासेष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमती देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु मदन्तु ॐ शान्ति शान्ति शान्तिः गच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः वर्धञ्जिगातु भेषज सन्नो अस्तु द्विपदे संचतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वातः पवतां मातरिष्वा सन्नस्तपतु सूर्यः सहानि सम्भवन्तु रस्वगो रात्रि
प्रतिधीयत समुशन यच्छत समादित्य उदेतुनः शिवानश्यन्तप भव सुमृडीका सरस्वती मा ते व्योमसन्दृशे क्रीडायैवास्त्वशिवास्त्वमध्वा त्वमन्त भूयास्ममावास्तच्छ्रक्ष्यवास्तस्य भूयास्मान् द्वेष्टियं च वयम् द्वेष्पाः प्रतिष्ठासे प्रतिष्ठावन्त भूयास्ममा प्रतिष्ठायाश्चेत्स्मक्य प्रतिष्ठस्य भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः आवातवाहि भेषजं विवातवाहि यत्रपः स्वगं हि विश्वभेषजो देवाना दूत ईयसे वाविमौ वातौ वात आसिन्धोरा परावतः दक्षं मे अन्य आवातु परान् वातु यद्रपः यदतो वातते गृहे भृतश्च निधिरहितः ततो नो देहि जीवसे ततो नो देहि भेषज ततो नो मह आवह वात आवातु भेषज सम्भर्मयो भर्न हृदे प्रण आयोगं सितारिषत् इन्द्रस्य गृहसितं त्वा प्रपद्ये स गुस्वः सहयन्मे अस्ति तेन प्रपद्ये भव प्रपद्ये शुभः प्रपद्ये भोर्भवः शुभः प्रपद्ये वायं प्रपद्येनार्ता देवतां प्रपद्ये स्मानमाखनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्ये ॐ प्रपद्ये अन्तरिक्षं उर्वन्तरं बृहदग्नयः पर्वताश्च यया वातस्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्युर्मापतं प्राणापानौ मा महाशेष्टं मयि मेधां मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्य भ्राजो दधातु युभिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः न मित्रवर्ण मामहन्तामदिते सिन्धु पृथिवी उतद्यौ कयानश्चित्र अभुवदोति सदा वृधः सखा कया सचिष्ठजावृता
कस्त्वा सत्यो मदानाम् मगं हेष्ठमत्सदन्धसः चिदारुजेवसु अभेषु नः सखीनाम पिता जरितॄणा स्योतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेधा ऋषय नाधमानाः अमध्वान्तमोर्नुहि पुर्धि चक्षर्ममध्यस्मान् निधयेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणां क्षयन्ति शर्षणीनाम् अपयाचामि भेषज सुमित्रा न आप औषधयः सन्तु धर्मित्रास्तस्मै भूया सर्योऽस्मान् द्वेष्टियं च वयम् वेश्मः अपहिष्ठावयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः स्मा अरङ्गमामभोयस्य क्षयाय जिन्वथा आपो जन यथा च नः पृथिवी शान्तासाग्निनाशान्तासामेशान्तासु जगं समयतो अन्तरिक्षगं शान्तन्तद्वायुना शान्तन्तन्मे शान्तगं सुचगं समयतो यः शान्तासादित्येन शान्तासामे शान्तासुचगं समयतो शिक्षां याख्या श्यामः वर्णस्वरः त्राबलं सामसन्तानः इत्युक्तशिक्षा ध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथ तः संहिताय उपनिषदं याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधि ज्योतिषमधिवेद्यमधि प्रजमध्यात्मः संहिता इत्याचक्षते अथाधिलोक पूर्वरूपं यौरतररूपं आकाशसन्धिः वायसन्धानम् इत्यधिलोकम् अथाधिज्योतिष अग्निः पूर्वरूपम् आदित्यमुत्तम तररूपसन्धिः वैद्युतसन्धान इत्यधिज्योतिषम् अथाधिविद्या आचार्यः
पूर्वरूपम् अन्तेवास्यतररूपम् विद्यासन्धिः प्रवचनकं सन्धानम् यद्यधिविद्यम् अथाधिप्रजा माता पूर्वरूपम् पितात्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्यधिप्रजम् अथाध्यात्मा अथराहणुः पूर्वरूपम् उत्तराहनरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् यध्यात्मम् इति मामहासगंहिताः एवमेता महासगंहिता याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनाद्येन सुवर्गेण लोकेन यच्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात्सं बभूव समेन्द्रो मेधया आस्पृणोतो अमृतस्य देवधारण भूयासं शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा कर्णा भ्याम् भोरिविश्रुवम् ब्रह्मणः गोसोऽसि मेधया विहितः श्रुतं मे गोपाया आवहन्ति वितन्वाना पूर्वाणा चिरमात् मनः सगुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह ओमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा श्रेयान् वश्यसो सानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा सहस्रशाखे भगाहं द्वजि मृजे स्वाहा यथा प्रवतायन्ति यथा मासा अहज्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रदिवेशोऽसि प्रमाभाहि प्रमापद्य स्वा भूर्भुवस्वरिति वा एतास्ति श्रोव्याहृतयः तासामुहस्मैतां चतुर्थे आहाचमस्यः प्रवेदयते मह इति ब्रह्मा स आत्मा अङ्गा अन्यन्
परिति वा अयं लोकः भुवरित्यन्तरिक्षं सुभरित्यसौ लोकः इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भव इति वायुः सुभरित्यादित्याः मह इति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वार्चः भुव इति सामानि भुवरिति यजोगंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः भुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते आवायेतश्चतस्रश्चतुर्थ चतस्रश्चतस्रो व्याहृतयः आयो वेद वेद ब्रह्म सर्वेऽस्मै देवा बलिमा वहन्ति एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतहिरण्मयः अन्तरेण तालुके एष तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्यशीर्षकपाले भूरिचग्नौ प्रतितिष्ठति भव इति वायौ भुवरित्यादित्य मह इति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत् ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षन्द्यौ दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक्त्वक् चर्ममागुंसग्स्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचते वाङ्क्तं वा इदगुं सर्वम् पाङ्क्ते नैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृतिः स्म वा
अप्यश्रावयेत्याश्रावयन्ति अमिति सामानि गायन्ति पुगुंसमिति शस्त्राणि सगुंसन्ति अमित्यध्वर्यः प्रतिगरं प्रतिगृह्णाति अमिति ब्रह्मा प्रसूति अमित्यग्निहोत्र मनुजानाति अमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्र वाजिरिव स्ववृतमस्मि द्रविणगं सवर्चस सुमेधा अमृतो क्षिताः इति त्रिसङ्गात् वेदानुवचन वेदमनुज्याचार्यन्ते वासिन मनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान् मां प्रमादाः आचार्याय प्रिगन्धनमाहृत्य प्रजातन्तु माव्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भोज्यैर प्रमदितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमादितव्य देवपितृकार्याभ्यां न प्रमादितव्य मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि के चास्मच्छ्रेयागंसा
ब्राह्मणाद्वयासनेन प्रस्वसितव्यम् अश्रद्धया देयम् श्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वृत्त विचिकित्सा स्यात् ये तत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणा सम्हर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेद उपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्माद्वक्तारम् ॐ शान्तिः सहनाभवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः ब्रह्मविदा आप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायाम् परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपक्षः अपानवुत्तरपक्षः आकाश आत्मा पृथिवीपुच्छं प्रतिष्ठा तदप्येष श्लोक भवति प्राणं देव अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये
प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्य एव शरीर आत्मा यः पूर्वस्य तस्मात् प्राणमयात् अन्यान्तर आत्मा मनोमयः एनैष पूर्णः सवा एष पुरुषविध एव तश्च पुरुषविधता अन्वयं पुरुषविधः तश्च यजुरेव शिरः ऋग्दक्षिणः पक्षः सामोत्तरपक्षः आदेश आत्मा अथर्वाङ्गिरस पुच्छं प्रतिष्ठा तदप्येष श्लोक भवति यतो वाचो निवर्तन्ते अप्राप्यमनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्य एव शरीर आत्मा पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः एनैष पूर्णः सवा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः ऋदं दक्षिणः पक्षः सत्यमुत्तरपक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानै यज्ञन्तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्म ज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेदा तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्य एव शरीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् विज्ञानमयात् अन्यान्तर आत्मानन्दमयः एनैष पूर्णः सवा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुष विधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोक भवति असन्नेव स भवति असत् ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेदा सन्तमेनन्ततो विदुरिति तस्यैष एव शरीर आत्मा यः पूर्वस्य अथातो नु प्रश्नाः उत विद्वानमल्लोकं प्रेत्य कश्चन गच्छति आहो विद्वान्
कृत्वा नमन लोकं प्रेत्या कश्चित् समश्नुता शोकामयत बहुश्चां प्रजायेयेति सतपोतप्यत ततपस्तप्त्वा इदगं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानु प्राविशत् तदनुप्रविश्य तच्छत्यच्छाभवत् निरक्तं च निरक्तं च निलजनं च निलजनं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोक भवति असद्वा इदमग्र आसीत् ततो वै सदजायत सदात्मानग्स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः केवायं लब्ध्वानन्ति भवति स्वह्येवान्यात्कः प्राण्यात् देश आकाश आनन्दो न स्यात् देशह्येवानन्दयाति यदा केवैष एतस्मिन्न दृश्येनात्मेने निरक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सो भयं गतो भवति यदा केवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुष तदप्येष श्लोको भवति కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలి కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు వెట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతివచ్చినా బంగారు వెట్టే వేలే పడతి నీ మై నింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ
మంగళమమ్మకుం సకల మంగళమంబుజనేత్రకుం మంగళమమ్మకుం సకల మంగళమంబుజనేత్రకుం జయామంగళమిందిరాసతికి మంగళమీయలమేలు మంగకుం మంగళమందు నీ మరియు మంగళమందును మంగళమందు నీ మరియు మంగళమందును దేవలోక దివ్యాంగనలెల్ల నీ సతికి నారతులిత్తురు వెంకటేశ్వర ఆ ప్రయచ్చ ప్రయచ్చ